नमो नमः। सर्वेभ्यः संस्कृतसम्भाषणकक्षायां स्वागतमस्ति। अद्य बुधवासरस्य दिनस्य शुभारम्भम् अकारान्त पुल्लिङ्ग सप्ताह क्रीडाः माध्यमेन करिष्यामः। दफ्तर, ट्यूबलाइट, इस्त्री, कुर्सी, ग्लास, पेपरवेट। कौन पहला हाँ चलो करो पॉइंट लखो तमारो। सादड़ी, पहाड़, वृक्ष, पलंग, दड़ो। पॉइंट लख बेटा तारो। मोबाइल, पायल। ચાલો બંને ગણી કાઢો કોના પોઈન્ટ વધારે છે, કોના પોઈન્ટ? વેરી ગુડ. ચાલો કોણ વિજેતા જાહેર થયું? વેરી ગુડ.